अत द्वितीयोऽध्यायः सांख्ययोगः संजय उवाच तं तदा कृपया विष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैभ्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुत्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्मोऽहं सङ्के द्रोणं च मधुसूदन विषुभिप्रतियोत्स्यामि पूजार्हावरिसूदन गुरुण हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरुणिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मन् कतरन्नोघरीयो यद्वा जयेम यदि वा नोजयेजुः यानेन हत्वा न जिनीविषामस् देवस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाव सपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्तऋषिकेशं गुडाकेशः परन्तप अयोच्चैति गोविन्दम् उक्त्वा तूष्णीं बहुवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच असोच्चानन्वसोच्चस्त्वं प्रज्ञावादांश्च भाससे गदासूनगदासूंश्च नानुशोषन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयम् अतः परं देहिनोऽस्मिन्यता देहे कौमारं यौवनं जरा तदद्देहान्तरप्राप्तिर् धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमप्पायिनो नित्यस्तां तितिक्षस्व भारत यं हि न व्यतयन्ते ते पुरुषं पुरुषर्षव समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नाशतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशति तद्विद्धि येन सर्वमिदं ततं विनाशमव्यसस्यास्य न कश्चित् कर्तुमर्हति अन्तमन्त इमे देह नित्यस्योक्ता शरीरिणः अनाशिनोऽप्रमेयस्य तस्माद्युध्यस्व भारत येनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येन मजमव्ययं कथं चफुर्चः पार्थ कं गादयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष एव च नित्यः सर्वगतस्थानुरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्माद्देवं विदित्वैवं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वामन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्म मृतस्य च तस्मादपहर्यार्येते न त्वं शोचितुमर्हसि अव्यक्तानीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिधेवन आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तदैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सुधर्मं विचावेक्ष्य न विकम्पितुमर्हसि धर्माद्युद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्
अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देव्यया सम्भावितस्य च कीर्तिर्मरणात् तिरिच्यते मया ततातु परतं मनिष्यन्ते तां महारथा येषां त्वं बहुमत भूत्वा याससि लाघवम् अवाक्षवादांश बहून् वदिष्यन्ति तवाकिदाः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्षते महिम् ततस्तस्मादुद्दिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभो लाभो जयाजयो तदा युद्धाय युज्यस्व नैवं प्राप्तमाप्स्यसि एष ते विहिताः साङ्ख्ये बुद्धिर्योगे त्वमां शृणु बुद्ध्या युक्तया पार्थ कर्मबन्धं प्रहस्यसि नेहा विक्रमणाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसात्मिका बुद्धिर्येकेह गुरुनन्दन बहुशाखाहि अनन्ताश्च बुद्धयोग्यवसायिनां यामिमां पुष्पितं वाचं प्रवदन्त्यभिपश्यतः वेदवातरतः पार्थ नान्यत्तस्तीति वादिनः कामात्मनस्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयाभृतचेतसां व्यवसात्मिका बुद्धिर्समानौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्तस्त्वो निर्योगक्षयमात्मवान् यावानर्थ उदपाने सर्वात्मा संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहे दुर्गोर्मा ते सङ्गोऽस्तु कर्मणि योगस्तक्कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्धौ समो भूत्वा समत्वं योगमुच्यते दूरे न हि अवरं कर्म बुद्धियोगाद् धनञ्जय बुद्धौ शरणमन्विच्य कृपणाफलहेतवः बुद्धियुक्तजहातिः युगो सुकृतदुष्कृते तस्माद्योगायुज्यस्व योगः कर्म कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त नामयम् यदा ते मोहबलिदं बुद्धिर्व्यतितरिष्यति तदा गन्धासि निर्वेदं श्रोतस्य च श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदास्त्यासि निश्चला समादौ वचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच चितप्रज्ञश्च का भाषा समाधिस्तस्य केशव स्थिति किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थान् मनोगतान् आत्मन्येवात्मना तुष्ट स्थितप्रज्ञस्ततोच्यते दुःखेषु अनुविघ्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधा सततीर्मुनिरुच्यते यः सर्वत् अभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाधिदन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानिव सर्वशा इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यश्च परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरति प्रसवं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्सु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतो हि आसो बुद्धो बुद्धि पर्यवस्तते नास्ति बुद्धियुक्तैः न चायुक्तस्य भावना न च भावेता शान्तिः रशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतं यन्मनो अनुविद्यते तदस्य हरति प्रज्ञा वायुर्नावमिभाहसि तस्माद्यस्य महाबाहो निघ्रीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि शा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सानिशा पश्यतो मुनेः आपूर्यमाणम् अचलप्रदिष्टं समुद्रमाप प्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे शशान्तमाप्नोति न कामकामी विहाय कामां यस् विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः शान्तिमधिगच्छति एषा ब्राह्मीस्थितिः पार्थ नैनं प्राप्य विमुह्यते
सिद्धावास्यामन्त कालेपि ब्रह्म निर्वाण मृच्छति ओम तत्सत इति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण।